अथ श्री विद्याप्रसन्नतीर्थविरचितं श्री नारसिंहाष्टकम्। श्री गुरुभ्यो नमः। हरिः ओम्। भवभयपरिहारं बालकाह्लादकारं नरं मृगगुरुगात्रं भूतसंभीतहारं सकलखलविदारं सर्वशक्यैकसारं सुजनकमलसूर्यं नारसिंहं नमामि। भवभयपरिहारं बालकाह्लादकारं नरमृगगुरुगात्रं भूतसंभीतहारं सकलखलविदारं सर्वशक्यैकसारं सुजनकमलसूर्यं नारसिंहं नमामि। सुरमुनिनिकरेण प्रार्थितं लोकशान्तये कनककशिपुगर्वोद्भरदक्षं कृदाढ्यं दितिसुततनयेढ्यं स्तम्भमुत्याट्यरोषात् सपदि सदसि दुष्ट्रं नारसिंहं नमामि। सुरमुनिनिकरेण प्रार्थितं लोकशान्तये कनककशिपुगर्वोद्भेदरक्षं कृदाढ्यं दितिसुततनयेढ्यं स्तम्भमुत्पाट्यरोषात् सपदि सदसि दृष्टं नारसिंहं नमामि। जय विजयसमाख्यौ दर्शकौ विष्णुलोके कुपितमुनिरोषावेशदग्धौ धरण्याम् असुरतनुसमेतौ भीमकाययौ प्रमत्तौ यदवतरणतिर्नौ नारसिंहं नमामि। जय विजयसमाख्यौ दर्शकौ विष्णुलोके कुपितमुनिपरोषावेशदग्धौ धरण्याम् असुरतनुसमेतौ भीमकाययौ प्रमत्तौ यदवतरणतिर्नौ नारसिंहं नमामि। विधिभवसुरमुख्यौ श्रीमुखैः प्रार्थितस्य प्रलयजलधिरौद्रं यस्य रूपं न शान्तं दितिजतनुजनुत्याप्राह सत्पूर्णमुग्रं तुमुरनखरशस्त्रं नारसिंहं नमामि। विधिभवसुरमुख्यौ श्रीमुखौ प्रार्थितस्य प्रलयजलधिरौद्रं यस्य रूपं न शान्तं दितिजतनुजनुत्याप्राह सत्पूर्णमुग्रं तमरुनखशस्त्रं नारसिंहं नमामि। दैत्याग्रोदरदलनेन रक्तसिक्तं सव्यक्ताशनिनिभतीक्ष्णदंष्ट्रशक्तिं प्रह्लादार्चितनारसिंहं मानतोऽस्मि। प्रह्लादार्चितनारसिंहं मानसोऽस्मि। दैत्याग्र्योदरदलनेन रक्तसिक्तं सव्यक्ताशनिनिभतीक्ष्णदंष्ट्रपङ्क्तिं प्रह्लादार्चितनारसिंहं मानतोऽस्मि। सद्भक्तिं सकलमुदारपूर्णचित्तं देहि त्वं तव चरितेषु नित्यशक्तिं भक्तानां दुरितनिवृत्तिकारणं त्वा श्रीमध्वार्चितनारसिंहं मानतोऽस्मि। सद्भक्तिं सकलमुदारपूर्णचित्तं देहि त्वं तव चरितेषु नित्यशक्तिं भक्तानां दुरितनिवृत्तिकारणत्वां
मध्वार्चितनारसिंहं मानतोऽस्मि। मद्वेषानुजमुनिरेव विष्णुतीर्थः संचक्रे सुचिरमपूर्वमन्त्रसिद्ध्यैः यत्रादौ शिवसुतनामके निवासं तन्मूलस्थितनारसिंहं मानतोऽस्मि। मद्वेषानुजमुनिरेव विष्णुतीर्थः संचक्रे शुचिरमपूर्वमन्त्रसिद्ध्यैः यत्रादौ शिवसुतनामके निवासं तन्मूलस्थितनारसिंहं मानतोऽस्मि। आदिव्याद्युपचय नाशमुख्यहेतुं संतानं सुमतिमथापि पूजकानां एतद्यात्तमखिलवन्द्यनारसिंहं कुक्केधिष्ठितमपि नौमि नागराजम्। आदिव्याद्युपचयनाशमुख्यहेतुं संतानं सुमतिमथापि पूजकानां एतद्यात्तमखिलवन्द्यनारसिंहं कुक्केधिष्ठितमपि नौमि नागराजम्। विद्याप्रसन्नतीर्थेन सुब्रह्मण्यनिवासिना नारसिंहाष्टकं चैतत्कृतं सद्भक्तिसाधनं मम इति श्री विद्याप्रसन्नतीर्थविरचितं श्रीनारसिंहाष्टकं सम्पूर्णं। श्रीकृष्णार्पणमस्तु।